मधुरम् भूक्तम् मधुरम् सूक्तम् मधुरम् रूपम् मधुरम् तिलकम् मधुरम् रणम् मधुरम् हरणम् मधुरम् मरणम् मधुरम् ममितम् मधुरम् शमितम् मधुरम् मधुरा माला मधुरा यमुना मधुरा वीथी मधुरा कलीलम् मधुरम् कमलम् मधुरम् ी दिदि जय श्रीकृष्ण जय कृष्ण दिदी वसुदे वसुतन्देवं कौसचाणो देवकी परमानन्दम् कृष्णो वन्दे जगद्गुरु वंदे जगदुरु सभी को जय श्री कृष्ण नमस्कार ओ श्री परमात्मने नमः श्रीमद् भगवत गीता अथ षोध्याय श्रीभगवान्वाच अनाश्रितः कार्यं कर्म, कर्म करोति यः ससन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुर्योगन्तौ विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगम् कर्म कारणमुच्यते योगारूढस्य तस्यैव शमत्कारणमुच्यते यदा नेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुर् आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोषसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चन सुहृन्मित्रुदासी न मध्यस्थ देश बंधुषु साधुष्वि पापेशु समुद्धिर्विशिष्य योगी यु जीत सतत आत्मा रहसी स्थित एकाकीयत चित्ता निराशीर परिग्रह शुचौ देशे प्रतिष्ठाप्यस्थिरमासनमात्मनः नात्युच्छितन्नातिनीचं चैलाजिनकुशोत्तरम् तत्रैकाग्रमनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्याद्योगमात्मविशुद्ध ये समं कायशिरो ग्रीवन् धारयन्नचलं स्थिरः सम्प्रेक्ष नासिकाग्रं सन्दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारिव्रते स्थितः मनस्संयम्यमच्चित्तो युक्त आसीत परः यो इञ्जन्नेवम् सदात्मानै योगी नियतमानसः शान्तिम् निर्वाण मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति कहा यदा विनियतं चित्तं आत्मन्ने वावतिष्ठते निस्पृह सर्वकामेभ्यो प्रत्युच्यते तदा यथा दीपो निवातस्थो नेगते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्त तन्निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्

तं विद्या दुःखसंयोगवियोग योगसञ्जनितं स निश्चयेन योक्तव्यो योगो निर्वीण चेतसा सङ्कल्पप्रभवान् कामा त्यक्त्वा सर्वान् शेषतः मनसैन्द्रिय ग्राम विनियम्य सतन शनैरुपरमे बुद्धिया धृतिगृहतया आत्मसंस मन न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्यै तद् आत्मन्येव वशन्दयेत् प्रशान्तमनसंहेनै योगिनं सुखमुत् तमं उपैति शांत रजसं ब्रह्म भूतम कल्मषं युञ्जन् देवं सनात्मानं योगी विगत कल्मषः सुखेन ब्रह्म संस्पर्शं अत्यंतं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूत आत्मने ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वञ्च मयि पश्यति तस्याहन्न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितयो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि सयोगी मयि वर्तते आत्मौपम् येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच यो यै योगस्त्वया प्रोक्तः साम्ये नमतु सूदन एतस्याहन्न पश्यामि चञ्चलत्वा स्थितिम् स्थिराम् चञ्चलम् हि मनः कृष्ण प्रमाथि बलवद्रुढम् मन्ये वायो सुदुष्करम् श्रीभगवानुवाच असंशय महाबाह मनो दुर्ग्रहम अभ्यास नुकतेयराग्ये गृह्य योगो दुष्प्रापैति मे मति वश्याम यतता शक्यो वाप्त अर्जुन उवाच

एतन्मे संशयम् कृष्ण चेतुमर्हस्य शेषतः त्वदन्य संशयस्यास्य चेत्ता न ह्युपपद्यते श्रीभगवानुवाच पार्थनैवेहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत्कश्चित् तात गच्छति प्राप्य पुण्य कृतां लोकान् पुष्ट्वा शाश्वती समाः शुचीनां श्रीमतां ये योग विजायते अथ योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगम् लभते पौर्वदेहिकम् यतते च ततो भूयसंसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्तमस्तु योगी संशुद्ध किलबिश अनेक जन्म संसिस्तो याति परा गति पश्चविभूदिको योगी ज्ञानी भोपिमतो दिका कर्मिभ्यश्चादिको योगी तस्माद्योगी भवार्जुना योगिनाम भिसर्वेशां मध्यते नांतरात्मना श्रद्धावान् भजते यो मां समेयुक्ततमो मतहा ॐ तत्सदिते श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु जय श्रीकृष्ण योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णौ वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरु ॐ श्रीकृष्णार्पणमस्तु जय श्रीकृष्णबुद्ध चरण सरोज रज निज मन मुकुरु सुधारि वरनौ रघुवर विमल जसु जोदाय कुफलचारि बुद्धिहीन तनु जनिके सुमिरो पवन कुमार बलबुधिर जय हनुमान ज्ञान सागर जय कपि सती मुनो कौजागर रामूता बल धा पुत्र पवन सुतनामा विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन वरन विराज सुवेसा कानन कुंडल कुंचित केसा हाथ वज्र और ध्वजा विराजे का शङ्कर सुवन केसरी नन्दन तेजप्रताप महाजगवन्दन विद्या चातुर राम काज करीवे को आतुर प्रभु चरित्र को रसिया राम लखन सीता मन बसिया रूप धरि सियहि दिखावा विकट रूप धरि लंक जरावा रूप धरि असुर संहारे राम चंद्र के काज सवारे लायस जीवन लखन जियाए, श्री श्री रघुवीर हर लाए, रघुपति की नी बहुत तुम मम प्रिय भरतहि सम भाई सहस वदन तुमरो सगावे अस कै श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनीसा, नारद सारद सहित अहिसा जम कुबेर दिक् कोविद कह सके कहाते तुम उपकार सुग्री कीन्हा राम मिलाय राज पद दीन्हा तुम्हारो मंत्र विभीषण माना लंकेश्वर भय सब जग जाना जुग सहस्र जो जन पर भू लील्योताहि मधुर फल प्रभु मुद्रिका मेलि मुख मेनि जलधि जलधिला गए अचरज नाही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे तेते, राम दुआरे तुम रखवारे हो तन आज्ञा बिनु पैसारे सब सुख लहे तुम्हारी सरना तुम रक्षक का को डरना आपन तेज संभारो आपै, तीनों लोक हाकते का निरंतर हनुमत वीरा, संकटते हनुमान छुडावे, मन क्रम वचन ध्यान जोलावे सब पर राम तपस्वी राजा, तिनके काज सकल तुम साजा और मनोरथ जो कोई लावे, सोय अमित जीवन फल पावे, चारो जुग पर ताप तुम्हारा सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन निधि के दाता सवर दीन जानकी माता राम रसायन तुम्हारे पासा सदा रहो रघुपति के दासा तुम्हारे भजन राम को पावे जनम जनम के दुख बिसरावे पुर जाई, जहाँ जन्म हरि कहाई, और देवता चित्तन धरई हनुमत से सर्व सुख करई, संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल बीरा जो सत बार पाठ कर कोई छोट ही बंदी महा सुख हो जो यह पढ़े हनुमान चालीसा हो सिद्धि सा की गौरी सा तुलसीदास सदा हरि चेरा की जय नाथर दय महडे जय श्री प्रभु पसियावर रामचंद्र की जय पवनसुत हनुमान की जय उमापति महादेव की जय जै। जय श्री कृष्ण धन्यवाद सभी को